श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डम् 61तमः सर्गः मधुवनप्रवेशः। ततो जाम्बवतो वाक्यम् अगृह्णन्तवनौकसः अङ्गदप्रमुखा वीरा हनूमांश्च महाकपिः प्रीतिमन्तस्ततः सर्वे वायुपुत्रपुरःसराः महेन्द्राग्रं परित्यज्य पुप्लुवुः प्लवकर्षभाः मेरुमन्दरसङ्काशा मत्ता इव महागजाः चादयन्त इवाकाशं महाकाया महाबलाः सभाज्यमानं भूतैस्तं आत्मवन्तं महाबलं हनुमन्तं महावेगं वहन्तैव दृष्टिभिः राघवे चार्तनिर्वृत्तिं कर्तुं च परमं यशः समाधाय समृद्धार्ताः कर्मसिद्धिभिरुन्नताः प्रियाख्यानोन्मुखाः सर्वे युद्धाभिनन्दिनः सर्वे रामप्रतीकारे निश्चितार्था मनस्विनः प्लवमानाः कमुत्पत्य ततस्ते काननौकसः नन्दनोपममासेदुः वनं द्रुमलतायुतं यत्तन्मधुवनं नाम सुग्रीवस्याभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरम् यद्रक्षति महावीर्यः सदा दधिमुखः कपिः मातुलः कपिमुख्यस्य सुग्रीवस्य महात्मनः ते तद्वनमुपागम्य बभूवुः परमोत्कटाः वानरा वानरेन्द्रस्य मनः कान्ततमं महत् ततस्ते वानरा हृष्टा दृष्ट्वा मधुवनं महत् कुमारमभ्ययाचन्त मधूनि मधुपिङ्गलाः ततः कुमारस्तान् वृद्धान् जाम्बवत्प्रमुखान् कपीन् अनुमान्य ददौ तेषां निसर्गं मधुभक्षणे ततश्चानुमताः सर्वे सम्प्रहृष्टा वनौकसः मुदिताः प्रेरिताश्चापि प्रनृत्यन्तो भवंस्ततः गायन्ति केचित् प्रणमन्ति केचिन्नृत्यन्ति केचित् प्रहसन्ति केचित् पतन्ति केचित् विचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचिदुपाश्रयन्ते परस्परं केचिदुपाक्रमन्ते परस्परं केचिदुपब्रुवन्ते परस्परं केचिदुपारमन्ते द्रुमाद्रुमं केचिदभिद्रवन्ति क्षितौ नगाग्रान्निपतन्ति केचित् महीतलात् केचिदुदीर्णवेगा महाद्रुमाग्राणि अभिसम्पतन्ति गायन्त्यमन्यः प्रहसन्नुपैति हसन्तमन्यः प्ररुदन्नुपैति रुदन्तमन्यः प्रणदन्तुपैति नदन्तमन्यः प्रणुदन्नुपैति समाकुलं तत्कपि सैन्यमासीन् मधुप्रपानोत्कटसत्त्वचेष्टं न चात्र कश्चिन्न बभूव मत्तो न चात्र कश्चिन्न बभूव तृप्तः ततो वनं तैः परिभक्ष्यमाणं द्रुमांश्च विध्वंसितपत्रपुष्पान् समीक्ष्य कोपादधिवक्त्रनामा निवारयामास कपींस्तान् सतैः प्रवृद्धैः परिभत्स्यमानो वनस्य गोप्ता हरिवीरवृद्धः चकार भूयो मतिमुग्रतेजा वनस्य रक्षां प्रति वानरेभ्यः उवाच कांश्चित् परुषाणि दृष्टम् असक्तमन्यांश्च तलैर्जघान समेत्य कैश्चित् कलहं चकार तथैव साम्नोपजगाम कांश्चित् सतैर्मदात् सम्परिवार्य वाक्यैः बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शितस्त्यक्तभयैः समेत्य प्रकृष्यते चाप्यनवेक्ष्य दोषम् नखैस्तुदन्तो दशनैर्दशन्तः तलैश्च पादैश्च समापयन्तः
मदात् कपिं तं कपयः समग्रा महावनं निर्विषयं च चक्रुः। इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये श्रीमत्सुन्दरकाण्डे 61तमः सर्गः।